दशकं 63 गोवर्धन उद्धारणम्। ददृशिरे किल तत्क्षणमक्षत स्तनितजृम्भितकम्पितदिक्तटाः सुषमया भवदङ्गतुलां गताः व्रजपदोपरिवारिधरास्त्वया विपुलकरकमिश्रैः तोयधारानिपातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजितशृण्वन् मा बिभीत्येत बाणीः कुलैः खलु गोत्रो दैवतं गोत्रशत्रोः विहितमिह सरुन्द्यात् को नु वा संशयोऽस्मिन् इति सहसितवादी देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालधोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानदस्तात् उपनिददत्तापस्तपद्मेन शैलं भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केलिलापादिलोले सविधमिलितधेनुः एकहस्तेन कण्डूयति सति पशुपालाः तोषमैषन्त सर्वे अतिमहान् गिरिरेश तु वामके करसरोरुहितं धरते चिरं किमिदमद्भुत अध्रिबलं न्विति त्वदवलोकिभिराकति गोपकैः अहदाष्ट्यम् अमुष्यवटोर्गिरिं व्यतितबाहुरसौ अवरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदात्पदं गलितसर्वजले च गणोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितदीसमुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपतेऽनुकूले च विनिर्गते भुवि विभो समुपाहितभूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि चितिधरोद्धरणे तव कश्रमः इति नुतस्त्रिदशैकमलापते गुरुपुरालय पालय मां गदात्। श्रीकृष्णशरणं मम गोपिका जीवनस्मरणं गोविन्द गोविन्द।